इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी अद्य दृश्य श्रव्य संवाद तंत्र माध्यमेन कोलकाता स्थितस्य चित्तरंजन राष्ट्रीय कैंसर संस्थानस्य द्वितीयं परिसरं उद्घाटयिष्यति। दूरदर्शन समाचारस्य द्विदिवसीय मेगा कॉन्क्लेव कितना बदला यूपी इत्यस्याः आयोजनम् अद्य लखनऊ नगरे भविष्यति। अपि च राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं साम्प्रतं यावत् देशे 67 लाख अष्टचत्वारिंशदुत्तरैकशतं कोटि लाभार्थिभ्यः सूच्यौषधं प्रदत्तम्। अथ च स्वस्थता प्रतिशतता समेध्य 97.81 परिमिता संजाता अस्ति। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। संकटमिदं इदानीमपि पूर्णतः न दूरीभूतम्। अतः भवन्तः प्रार्थयन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, अपि च अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानता अपि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्य श्रव्य अन्तर्जालीय माध्यमेन कोलकाता स्थितस्य चित्तरंजन राष्ट्रिय कैंसर संस्थानस्य द्वितीयं परिसरं उद्घाटयिष्यति। कैंसर रोगेण ग्रस्तानां जनानां विवर्धमानां संख्यां दृष्ट्वा एतस्य संस्थानस्य विस्तारः विधीयते। अयं परिसरः 30.5 लाख मूल्य व्ययेन निर्मितः अस्ति। एतेषु प्रायः 400 कोटि रूप्यकाणि केन्द्र प्रशासनेन दत्तानि सन्ति। एतदतिरिक्तं मूल्यं पश्चिम बंगाल प्रशासनेन प्रदत्तम् अस्ति। परिसरे 60+400 चिकित्सकीय सुविधायुतानां शयनविष्टरानां व्यवस्था प्रकल्पिता अस्ति। दूरदर्शन समाचारस्य द्विदिवसीय मेगा कॉन्क्लेव कितना बदला यूपी इत्यस्याः आयोजनम् अद्य लखनऊ नगरे भविष्यति। अस्याः मेगा कॉन्क्लेव इति बृहत् सभायाः उद्घाटन सत्रे केन्द्रीय सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः भागं ग्रहीष्यति। अस्याः आरम्भं डबल इंजन का तंत्र आया है जीत का मंत्र इत्यनेन साकं भविष्यति। यः उत्तर प्रदेशे आगामी निर्वाचनाय भाजपा पार्टी इति दलस्य रणनीतौ केन्द्रितं एकं सत्रं वर्तते, यस्मिन् नैके गणमान्य जनाः राजनीतिक जनाश्च भागं ग्रहीष्यन्ति। अस्याः समापनं श्वः राज्यस्य मुख्यमन्त्रिणः योगी आदित्यनाथस्य विशेष साक्षात्कारेण समं भविष्यति। उत्तरप्रदेशस्य मुख्यमन्त्रिणा योगी आदित्यनाथेन स्वीय ट्वीट सन्देशे लिखितं यत् राज्ये कृषकेभ्यः निज नलकूपस्य विद्युत्मानेषु 50% यावत् न्यूनीकरणं भविष्यति। अनेन निर्णयेन प्रायः 13 लाख कृषकेभ्यः लाभः भविष्यति। केन्द्रीय गृहमन्त्री भाजपा नेता च अमित शाहः कथितवान् यत् अस्मिन् वर्षे मणिपुर राज्य महासभा निर्वाचने दलं 3 सूत्राणि आलक्ष्य युध्यति। एतानि सूत्राणि सन्ति नवाचारः, आधारभूत संरचना, एकीकरणं च। इदं वक्तव्यम् असौ दृश्य श्रव्य अन्तर्जालीय माध्यमेन इम्फाले 14.25 लाख नवविंशति विकास परियोजनानां उद्घाटन समारोहे प्रदत्तवान्। शाहेन उक्तं यत् अस्थिरतायाः, उग्रवादस्य, असमानतायाः च कारणेन विगतेषु 15 वर्षेषु कांग्रेस प्रशासनं मणिपुरस्य विकासे विफलम् अभवत्। देशे साम्प्रतं यावत् 30.6 लाख ओमिक्रॉन रोगस्य प्रकरणानि पुष्टिंगतानि इति वार्ताः।